ओम अथ सप्तमोऽध्यायः। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्छी। राजोवाच ओं विचित्रवदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् ओं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकारशुम्भो यत्कर्मानुशुम्भश्चातिकोपनः। ऋषिरुवाच ओं चकारकोपमुतरं रक्तबीजे निपातिते शुम्भासुरोऽनुशुम्भश्च हतेष्वन्येषु चाहवे ओं हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन् शुम्भोधा मुख्यया सुरसेनया ओं तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्तष्टौ उट्टपुटाः क्रुद्धा हन्तुं देवीमुपाययोः ओं आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धन्तु मातृभिः ओं ततो युद्धमतीवासीत् देव्या शुम्भरिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिववर्षतोः ओं चिच्छेदास्ताञ्छरान्ताभ्यां चण्डिका स्वशरोत्करैः ओं ताडयामास चाङ्केषु शस्त्रौघैरसुरेश्वरौ ओं निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन् मूर्धनसिंहं देव्या वाहनमुत्तमम् ओं ताडिते वाहने देवी क्षुरप्रेणासमुत्तमं निशुम्भस्यासु चिच्छेदा चर्मचाप्यष्टचन्द्रकम् ओं छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः ओं तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागताम् ओं कोपाध्मातो निशुम्भोऽथा शूलं जग्राहदानवः ओं आयातमुष्टिपातेन देवी तच्चाप्यचूर्णयत् ओं आविव्याधगदां सोऽपि चिक्षेपचण्डिकां प्रति ओं सापि देव्या त्रिशूलिना भिन्ना भस्मत्वमागता ओं ततः परशु हस्तन्तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले ओं तस्मिन् निपतते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् ओं स रथस्थस्तदात्युच्चैः गृहीतपरमायुधैः भुजैरष्टाभिरतैः व्याप्याशेषं वभौ नभः ओं तमायान्तं समालोक्य देवी शङ्खमवादयतु ओं ज्याशब्दञ्चापि धनुषश्चकारातीव दुस्सहम् ओं पूरयामास खगभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिन ओं ततस्सिंहो महानादैस्त्याजिते महामदैः पूरयामास गगनङ्गान् तथैव दिशो दिश ओं ततः काले समुत्पत्य गगनं क्ष्मामताडयतु कराभ्याम् ओं तन्निनादेन प्राक् स्वनास्तेति रोहिताः ओं अट्टाट्टहासमशिवं शिवदूतीचिकारः ओं तैः शब्दैरसुरास्त्रेषु शुम्भस्कोपं परं ययौ ओं दुरात्मन् तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं दैवैराकाशसंस्थितैः ओं शुम्भेनागत्य याशित्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभासा निरस्ता महोल्कया ओं सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनिस्वनो घोरोजितवानवनीपते ओं शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहिताञ्छरान् चिच्छेदस्व शरैरुग्रैः शतशोधसहस्रशः ओं ततः सा चण्डिका क्रुद्धा शूरेणाभिजघानतम् ओं स तदाभिहतो भुवौ मूर्छितो निपपातः ओं ततोऽनुशुम्भस्य प्राप्य चेतनामात्रकार्मुकः आजघानसरेर्देवीं काळीं केसरणं तथा ओं पुनश्च कृत्वा बाहूनामयुतं धनुजेश्वरः चक्रायुतेन दिग्विजश्छादयामास चण्डिकाम् ओं ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वसरैश्चायिकांश्च तान् ओं ततोऽनुशुम्भो वेगेन गदामादाय चण्डिकाम् आभ्यथावत वैहन्तुं दैत्यसेना समावृतः ओं तस्यापतत एवाशु खड्गेन शतधारेण गदां चिच्छेदचण्डिका ओं स च शूलं समादधि ओं शूलहस्तं समायान्तं निशुम्भममरार्दनं हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका ओं भिन्नस्य तस्य शूलेन हृदयान् विस्मृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् ओं तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्तदा शिरश्चिच्छेदखड्गेन ओं ततोऽसावपतद्भुवि ओं ततः सिंहस्य खादोग्रदंष्ट्राक्षुण्णशिरोधरान् ओं असुरांस्तांस्तथा काली ओं शिवदूती तथा अपरान् ओं कौमारी शक्तिनिर्भिन्नाः केचुन्नेषुर्महासुराः ओं ब्रह्माणि मन्त्रपूतेन तूयेनाज्ञैरिराकृताः ओं माहेश्वरी त्रिशूलेनाभिन्नाः पेतुस्तथा परे ओं वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि ओं खण्डं खण्डं च चक्रेण वैष्णव्या दानवाः कृताः ओं वज्रेण चैन्द्रीहस्ताग्रविमुक्तेन तथा परे ओं नखैर्विदारितांश्चान्ये नारसिंह्या महासुराः ओं केचिन्नष्टा महाहवातु ओं भक्षिताश्चापरे काली शिवदूती मृगाधिपैः ऋषिर्वाच ओं निशुम्भन्निहतं दृष्ट्वा भ्रातरं प्राणसंवितं हन्यमानं बलञ्जीवा शुम्भः क्रोधोऽब्रवीद्वचः ओं बलावलेपाद्दुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिनी ओं एकैवाहं जगच्चित्रा द्वितीया का ममापरा
पश्यैतादुष्टमय्येव विंशत्यो मद्विभूतयः ऋषिर्वाच ॐ ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनौ जग्मुरेकैवासीत् तदाम्बिका ॐ अहं विभूत्या बाहुभिरिह रूपैर्यदा स्थिता तत्संहृतं मयैकीवा तिष्ठाम्याजौ स्थिरो भुव ऋषिर्वाच ॐ ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पाश्यतां सर्वदेवानामसुराणां च दारुणम् ॐ शरवर्षैश्चितैः शस्त्रैः तथा स्त्रैश्चैव दारुणैः तायोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम् ॐ दिव्यान्यस्त्राणि शतशो मुञ्चेयान्यथाम्बिका बाभञ्जतानि दैत्येन्द्रः तत्प्रतिघातकर्तृभिः ॐ मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बाभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ॐ दिव्यवर्षसहस्रं तु गतमासीद्विषां पतिः देव्या शुम्भस्योभयोस्तु युद्धतोश्च भयङ्करम् ॐ विमानस्थास्तदा देवारुषयस्य बभाषिरे नानाप्येवं विधं युद्धं प्रागासीद्भविता न च ॐ तातशरशतैर्देवीमाच्छादयत सोऽसुरः ॐ सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः ॐ छिन्दे धनुषु दैत्येन्द्रस्तथा शक्तिमथा तदे ॐ चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम् ॐ ततः खड्गमुपादाय शतचन्द्रञ्च भानुमतु आभ्यधावत तां देवीं दैत्यानामधिपेश्वरः ॐ तस्यापतते एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैश्चतैर्बाणैश्चर्मचार्ककरामलम् ॐ अश्वांश्च पातयामास रथं सारथिना सह ॐ हताश्वः तदा दैत्यश्छिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः ॐ चिच्छेदापततस्तस्यामुद्गरं ऋषिदैश्वरैः ॐ तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् ॐ समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्याः ॐ तञ्चापि सा देवी तलेनोरस्य ताडयतु ॐ तलप्रहाराभिहतो निपपातमहीतले ॐ स दैत्यराजः सहसा पुनरेव तथोत्थितः ॐ उत्पत्य च प्रगृह्योच्चैर्देवीङ्गगणमास्थितः ॐ तत्राभिसा निराधारायुधे तेन चण्डिका ॐ नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकम् ॐ ततोऽनुयुद्धं शुचिरं कृत्वा तेनाम्बिकातः उत्पात्य भ्रामयामासा चिक्षेपधरणीधरे ॐ सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगतः आभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया ॐ तमायान्ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामासा भित्त्वा शूरेण वक्षसि ॐ स गतासुः पपातोर्व्यां देवी शूलाग्रभिक्षतः चालयन् सकलां पृथ्वीं साब्धद्वीपां सपर्वतां ॐ ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवापा निर्मलं चाभवन्नभः ॐ उत्पातमेघास्तोल्काये प्राकाशंस्ते शमययुः सरितो मार्गवाहिञ्चस्तथा संस्तत्र पादिते ॐ ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् ॐ गन्धर्वा ललितं जगुः ॐ अवादयुंस्तथैवान्ये ॐ ननृतुश्चाप्सरोगणाः ॐ वपुः पुण्यास्तथा वाताः ॐ सुप्रभो भूद्दिवाकरः ॐ जज्वलुश्चाग्नयः शान्ताः ॐ शान्ता दिग्जनितस्वनाः ॐ मोचुः पुष्पवर्षाणि दिवि देवाभिमानकाः ॐ धर्मकार्याण्यवर्तन्ता देवा जाताः विर्भुजः ॐ इति श्रीमार्कण्डेय महापुराणान्तर्गत सावर्णिकमन्वन्तर्कथान्तर्गत देवी महात्म्यान्तर्गतो निशुम्भशुम्भवधत्वेन प्रसिद्धः मूलश्लोकमन्त्रविभागे नवशतीमन्त्रमालायां सप्तमोऽध्यायः समाप्तः। श्रीपरमेश्वरार्पणमस्तु।